श्रीमद्भागवतं पञ्चमस्कन्धः अध चतुर्थोऽध्यायः 13వ श्लोकम् यवीयांश एकाशदीगे जायन्ते याः पितुरादेशकरा महाशालीना महाश्रोत्रिया यज्ञशीलाः कर्मविशुद्धा ब्राह्मणा बभूवुः भगवान् ऋषभ सज्ञ आत्मतन्त्रग स्वयं नित्यनिवृत्तान् अर्थपरम्परग केवलानन्दानुभव ईश्वर एव विपरीत वत्कर्माणि आरभमानक कालेनानुगतं धर्ममाचरणे नोपशिक्ष यन्न तत् पिता सम उपशान्तो मैत्र कारुणिको धर्माट यश प्रजानन्द मृतावरोधेन कृकेषु लोकं नियमयत् यच्चीर्षन् याचरितं तत्तत् अनुवर्तते लोकः यत्यपि स्वविदितं सकलधर्मं भ्रामं कुख्यं ब्राह्मणैः दर्शित मार्गेण सामादिभिरुपायैर्जनतामनुशशास द्रव्य देश कालवयः श्रद्धा त्रिऋत्विक विविधो देशोपचितै सर्वैरपि क्रतुभिर्यथोपदेशं सदकृत्वा इयाज भगवदर्शभेन परिरक्ष्यमान एतस्मिन् वर्षेण कश्चन पुरुषो वाञ्छते अविद्यमानम् इवात्मनो अन्यस्मात् कथञ्चन किमपि कर्किचित् वेक्षते भर्तर्यनुवसनं विजृम्भे तस्नेहाते शयमन्तरेण स कदाचित् डमानो भगवान् ऋषभो ब्रह्मावर्तकतो ब्रह्मर्षि प्रवरसभायां प्रजानां निशामयन्ते नामात्म जानवहितात्मन प्रश्रय प्रणय पर श्रुयन्द्रितान् अपि उपशिक्षयन्निते होवाच। इति श्रीमद्भागवतमहापुराणे पञ्चमस्कन्धे चतुर्थोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।